गीर्वाण्यैरट्यमानो दशमुखनिधनम् कोसले शृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माभृते पायसाग्रम् तद्भुक्त्या तत्पुरन्द्रीष्वपि तिसृषु समम् जातगर्भासु जातो रामस्त्वम् लक्ष्मणेन स्वयमत भरतेनापि शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमवितुम् लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताध्वकेदः नृणाम् त्राणाय बाणैर्मुनिवचनबलात् ताटकम् पाटयित्वा लब्ध्वा स्मादस्त्रजालम् मुनिवनमगमो देवसिद्धाश्रमाख्यम् मारीचम् द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्याम् कुर्वन्नहल्याम् पथि पदरजसा प्राप्य वैदेहगेहम् बिन्दानश्चान्द्रचूडम् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यम् प्रातिष्ठतास्त्वम् त्रिभिरपि च समम् भ्रातृवीरैः सधारैः आरुन्दानेरुषान्धे भृगुकुलतिलके सङ्क्रमय्य स्वतेजो याते यातोऽस्य योध्याम् सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्यादिवासम् तातारब्धोऽभिषेकस्तव किल विहतः केकयादीशपुत्र्या तातोऽख्यायातु कामो वनमनुजवधू संयुतश्चापधारः तातोऽख्यायातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वम् जटाचीरधारी नावासन्तीर्य गङ्गामधिपदवि पुनस्तम् भरद्वाजमारान् नत्वा तद्वाक्यहेतो रतिसुखमवश्चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्थिकिन्नम् खलु भरतमुखा स्वर्गयातम् स्वतातम् तप्तो दत्त्वाम्बुतस्मै निददित भरते पादुकाम् मेधिनीम् च आत्रिम् नत्वात गत्वा वनमतिविपुलम् दण्डकम् चण्डकायम् हत्वा दैत्यम् विराधम् सुगतिमकलयश्चारुभोषारभङ्गीम् नत्वागस्त्यम् समस्ता शरनिकरसपत्राकृतिम् तापसेभ्यः प्रत्यश्रौषि प्रियैषि तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पतिपितृसुहृदम् वीक्ष्य भूयो जटायुम् मोदाद्गोदातटान्ते परिरमसि पुरा पञ्चवट्याम् वधूट्या प्राप्ताया शूर्पणख्याः मदनजलधृतेरर्थने सहात्मा त्वाम् सौमित्रो विसृज्य प्रबलतमरुषा तेन निर्लोननासाम् दृष्ट्वैनाम् दृष्टचित्तम्
करमभिपतितम् दूषणम् च त्रिमूर्धम् व्याहिंसीराशरानप्ययुत समधिकाम् सक्षणादक्षतोष्माम् सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीचमाया सारङ्गम् सारसाक्ष्या स्पृहितमनुगतप्रावदीर्बाणघातम् तन्माया क्रन्दनिर्यापित भवदनुजाम् रावणस्तामहाशीत् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्त्वद्वदोपायलाभात् भूयस्त्वन्विचिन्वन्नः हृतदशमुख स्वद्वधूमध्वदेने तृप्त्वा याते जटायो दिवमत सुहृद प्रार्थनो प्रेतकार्यम् गृह्णानम् तम् कबन्धम् जगनित शबरीम् प्रेक्ष्य पम्पातटे त्वम् सम्प्राप्तो वातसूनुम् वृषमुदितमनः पाहि वातालयेशः।